नमस्ते सदा वत्सले मातृभूमे त्वया हिन्दुभूमे सुखं वर्धितो। Ragazzi, piedi, piedi, alzate. महामङ्गले पुण्यभूमे त्वदर्थे पदद्वेषकायो। Rimanete नमस्ते piedi. नमस्ते प्रभो शक्तिमन हिन्दुराष्ट्राङ्गभूता इमे सादरं त्वां नमामो वयम्। त्वदीयाय कार्याय बद्धा कथीयं शुभामाशिषं देहि तत्पूर्तये। अजय्यां च विश्वस्य देहि शक्तिं सुशीलं जगत्येन नम्रं भवेत्। श्रुतं चैव यत्कण्टकाकीर्णमार्गं स्वयं स्वीकृतं नः सुखं कार्ये। समुत्कर्षणं श्रेयसस्येकमुत्क्रं परं साधनं नाम वीरव्रतम्। तदन्तः स्फुरत्वक्षयध्येयनिष्ठ रदन्तः प्रजागर्तुति। दिगम्बरे मनो विनोदं हेतुवस्तुनि जदा भुजङ्ग पिङ्गल स्फुरत्तनामणि प्रभा कदम्ब कुङ्कुम द्रव प्रलिप्त दिग्वदो मुखे मदन्त सिन्दुर स्फुरत्वगुत्तरीय मेदुरे मनो विनोदमद्भुतं बिभर्तु भूतभर्तरि। ॐ नमः शिवाय। सदा शिवं भजाम्यहं, सदा शिवं भजाम्यहम्। ॐ नमः शिवाय। भारत माता की जय! नाव काय तुमचं? माझं माही माही गुरुजी म्हणून मला इथं ओळखतात. 22 वर्षापासून इथे आहे सर आणि सगळं मी शिकवलं इथे. हा. आणि भाऊ पण तिथे काय करतो? आहे. इथे मी सर योगा आणि संस्कृत शिकवतो, आरती आणि यांना. किती आहे तुमचे शिष्य? सर, इथे तर माझे कमीत कमी 2 लाख पर्यंत. 2 लाख? Yes. आणि आयुर्वेदिक मध्ये किती वर्ष झाले तुम्हाला? मला इथे 20 वर्ष झाले. 20 वर्ष झाले. नमस्ते सदा वत्सले मातृभूमे त्वया हिन्दुभूमे सुखं वर्धितो। Ragazzi, piedi, piedi, alzate. महामङ्गले पुण्यभूमे त्वदर्थे पदद्वेषकायो। Rimanete नमस्ते piedi. नमस्ते प्रभो शक्तिमन हिन्दुराष्ट्राङ्गभूता इमे सादरं त्वां नमामो वयम्। त्वदीयाय कार्याय बद्धा कथीयं शुभामाशिषं देहि तत्पूर्तये। अजय्यां च विश्वस्य देहि शक्तिं सुशीलं जगत्।